त्रिधाहितं त्रिदाहितं त्रिदाहितं फणिभिर्गुह्यमानं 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 गविदेवासो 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 घृतमन्वविन्दन् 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 इन्द्रयेकगुम् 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 सूर्य एकं जजान सूर्य एकं जजान सूर्य एकं जजान वेनादेकग् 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 स्वधया सदया स्वदया निष्ठचक्षुः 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 यो देवानां यो देवानां प्रथमं पुरस्तात् प्रथमं पुरस्तात् विश्वाधिया विश्वाधियो विश्वाधियो रुद्रो महर्षिः रुद्रो महर्षिः रुद्रो महर्षिः हिरण्यगर्भम् हिरण्यगर्भं हिरण्यगर्भं पश्यत जायमानगुम् पश्यत जायमानगुं पश्यत जायमानगुं स नो देवः शुभया स नो देवः शुभया स नो देवः शुभया स्मृत्या संयुनक्त स्मृत्या संयुनक्तु स्मृत्या संयुनक्तु यस्मात् परम् यस्मात् परं न परमस्ति न परमस्ति न परमस्ति किञ्चिद्यस्मान् किञ्चिद्यस्मान् नाणीयो नानीयो न ज्यायो अस्ति न ज्यायो अस्ति न ज्यायो अस्ति कश्चित् कश्चित् वृक्ष इव वृक्ष इव स्तब्धो स्तब्धो दिवि तिष्ठा दिवि तिष्ठा त्येकस्तेनेदम् येकस्तेनेदं पूर्णम् पूर्णं पुरुषेण सर्वम् पुरुषेण सर्वं न कर्मणा न कर्मणा न प्रजया न प्रजया धनेन धनेन त्यागेनैके त्यागेनैके अमृतत्वमानसुः अमृतत्वमानसुः परेण नाकम् परेण नाकं निहितं गुहायाम् निहितं गुहायां बिभ्राजते तत् विभ्राजयेतत् यतयो विशन्ति यतयो विशन्ति वेदान्तविज्ञान वेदान्तविज्ञान सुनिश्चितार्था सुनिश्चितार्था
कृतार्थः संन्यासयोगात् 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 यतया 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 शुद्धसत्त्वाः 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 ते ब्रह्मलोके ते ब्रह्मलोके तु परान्तकाले परान्तकाले परामृतात् परामृतात् परिमुच्यन्ते सर्वे परिमुच्यन्ति सर्वे दहरं विपापम् दहरं विपापं परमेस्मभूतम् परमेस्मभूतं यत्पुण्डरीकम् यत्पुण्डरीकं पुरमध्या सर्गस्त्वं तत्रापि दहरम् गगनं विशोका तस्मिन् यदन्तः तदुपासितव्यं यो वेदादो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य प्रकृतिलीनस्य